अस्तु मङ्गलं कुर्मः मान्यः ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणः सेव्यतामक्षयो धीराः श्रिये च नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः। अस्माभिः गते पाठे यद्यत् पठितं तत् सकृत् स्मरामः। वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमस्य काण्डस्य स्वर्गवर्गं पठन्तः स्मः। चतुष्षष्टितमः पाठः अस्य स्वर्गवर्गस्य प्रवृत्तः। किञ्च पञ्चषष्टितमः श्लोकः। तत्र पद्यार्धेन शीघ्रस्य एकादशसु नामसु सत्वरं चपलं तूर्णम् अविलम्बितमाशु च इमानि नामानि पठितानि। किञ्च निरन्तरस्य नवसु नामसु सतत अनारत अश्रान्त सन्तत अविरत अनिश इति एतानि च नामानि पठितानि। निरन्तरस्य नवसु नामसु अवशिष्टानि कानिचन नामानि सन्ति, तानि अधुना पठनीयानि सन्ति। एवञ्च पञ्चषष्टितमस्य पाठस्य आरम्भः अधुना अस्माकं क्रमे भवति। तत्र अहं फलकं दर्शयामि। हम्म, फलकं दृश्यते इति चिन्तयामि मन्ये। दृश्यते महोदय। तर्हि तत्र नैरन्तर्यस्य नामसु अग्रे कथयति। अत्र पश्यन्तु। नित्यानवरताजस्रमपि, नाम नित्यम् अनवरतम् अजस्रम् अपि नैरन्तर्यस्य नामसु इमानि नामानि भवन्ति इति भावः। तर्हि अत्र पश्यन्तु। नियमेन भवम् इत्यर्थे त्यप्नेर्ध्रुवे इति वार्तिकेन नि इत्यस्मात् शब्दात् त्यप् इति प्रत्ययः भवति। त्यपः त्य इति अवशिष्यते। तत्र ल्यप् नास्ति, त्यप् अस्ति, त्य। अतः ध्रुवे, ध्रुवे नाम नित्यार्थे, ध्रुवः नाम नित्यः, स्थिरः, नाशरहितः। अ, अतः नित्य तद्धितप्रत्ययः एषः। ततः विभक्तिकार्ये कृते नित्यम् इति सिद्ध्यति। ततः अग्रे एकं श्लोकं कथयति। नित्यं स्यात् सन्ततेऽपि च शाश्वते त्रिषु इति। हम्म। नाम एतत् मेदिनीकोशस्य पङ्क्तिः भवति एषा। हा। नित्यम् इति सन्ततेऽपि, नाम सन्ततं नाम नैरन्तर्यं, शाश्वते अपि भवति। शाश्वतार्थे त्रिषु अपि लिङ्गेषु भवति। शाश्वत नित्यः ईश्वरः, नित्या शक्तिः, नित्यं ब्रह्म इति शाश्वतार्थः यदि विवक्षितः तर्हि तु त्रिषु लिङ्गेषु नैरन्तर्यार्थे विवक्षितः तर्हि नपुंसकलिङ्गे एव इति भावः। ततः अग्रे अस्ति अनवरतं। तद्विषये किं कथयति। नास्ति अवरतं यत्र अवुपसर्गपूर्वकात् रम् धातोः क्तप्रत्ययान्तः अवरतशब्दः सिद्धः भवति। अविद्यमानम् अवरतं यस्यति बहुव्रीहौ नयोस्तिर्थानां वाचो वाचोत्तरपदलोपः इति बहुव्रीहिः तत्र भवति वार्तिकेन। अतः न अवरतम्
नुडागमः अनवरतं न लोपो नयः इति तु भवति एव अनवरतम् इति सिद्धं भवति अवरतं नाम विरतं नाम यत्र विरामः अस्ति तद् अवरतं तस्य अपोजिट् अनवरतं नाम निरन्तरम् इत्यर्थः सम्यक् तदनन्तरं शब्दः अस्ति अजस्रम् तद्विषये कथयति न जस्यति जसु मोक्षणे इति धातुः अस्ति तर्हि नै उपपदपूर्वकात् जस् धातोः नमिकम्पि इत्यादि सूत्रद्वारा र प्रत्ययः भवति न जस् र र इत्यत्र अ, र इति प्रत्ययः एव न लोपो नयः इत्यनेन नकारस्य नकारस्य लोपः भवति अजस्र अजस्रा इति सिद्धं भवति अजस्रम् इति कोऽर्थः नैरन्तर्यम् इत्येव अर्थः अस्ति अस्य सततम् अजस्रं शब्द अवव्या अवव्ययावपि कथमिति शब्दावव्यावपि नित्यपर्यायौ स्तः एतत् अ, द्रष्टव्यं सततम् अजस्रं शब्द अवव्या अवव्ययौ अपि न ज्ञायते अथवा अव्ययौ न अव्ययं तु अव्ययशब्दः यद्यपि उभयलिङ्गी भवति स्त्रीलिङ्गे अपि भवति पुल्लिङ्गे अपि भवति परन्तु अत्र किं विवक्षितं स्यात् कथमस्य विभागः स्यात् शब्दौ व्ययावपि शब्दौ अवव्ययावपि अवव्ययौ अपि किं विवक्षितं स्यात् अत्र द्रष्टव्यं नित्यपर्यायौ स्तः नाम नित्यार्थस्य पर्यायौ एतौ भवतः सततम् अजस्रम् इति एतत् चिन्तनीयमस्ति भवन्तः अपि चिन्तयन्तु अग्रे किञ्चित् शब्दौ अव्ययौ अपि शब्दद्वयम् अव्ययौ हाँ शब्दौ अव्यय हाँ आवादेशः जातः इति वा सम्यक् उत्तमम् एवं रीत्या शब्दौ अव्ययौ हाँ तर्हि आवादेशः जातः शब्दावव्ययौ सम्यक् धन्यवादः तर्हि हाँ किमायातं नाम एतत् शब्दद्वयं सततम् अजस्रमिति अव्ययौ अपि अस्ति सत्यं तदेव अव्ययशब्दः केवलं नपुंसकलिङ्गे एव अस्ति इति नास्ति प्रायः अर्धर्चादिगणे पठितत्वात् उभयलिङ्गी भवति अव्ययशब्दः इति अहं कदाचित् कुत्रचित् पठितवान् कोशे पश्यामः चेत् ज्ञायेत नित्यपर्यायौ स्तः अग्रे किं कथयति अ, हा तत्र अव्ययत्वे प्रमाणं ददाति इति चिन्तयामि शश्वत् अभीक्षणं नित्यं सदा सततम् अजस्रम् इति सातत्ये इति अव्ययप्रकरणे आपिशरेः आपिशरि आचार्यस्य ग्रन्थे अव्ययप्रकरणे एवं रीत्या अव्ययेषु परिगणितं वर्तते सततशब्दः अजस्रशब्दश्च शब्दावव्ययावपि नाम शब्दौ अव्ययौ अपि स्तः इति भावः इति निरन्तरस्य नाम्नाम् एषा चर्चा अत्र कृता सम्यक् इदानीम् अग्रे किम् अस्ति तत्र अतिशयस्य 14 नामानि सन्ति अतिशयो भरः अतिवेलभृशात्यर्थातिमात्रोद्गाढनिर्भरम् तीव्रैकान्तनितान्तानि गाढबाढदृढानि च अत्र षट्षष्टितमं श्लोकं पश्यामः अग्रिमं
पद्यम् अग्रिमे पाठे पठिष्यामः। तत्र आदौ गतश्लोकस्य किञ्चित् अंशः अस्ति। अथातिशयो भरः। अथ नाम आरभ्यते अधुना अतिशयस्य नाम्नां विवेचनम् अधुना आरभ्यते। तत्र प्रथमः अस्ति अतिशयशब्दः। किं कथयति? सततं क्रियान्तरैः अव्यवधानम्। सततं यत् पूर्वं पठितं नाम नैरन्तर्यं, तत्र अन्यासां क्रियाणां व्यवधानं न भवति। यद् यद् एकम् आरब्धं तद् नैरन्तर्येण चलति, एका एव काचित् क्रिया। अन्यस्याः क्रियायाः अथवा अन्यया क्रियया तत्र व्यवधानं न क्रियते इति भावः। अतिशयस्तु पौनः पुण्यम् इति। अतिशयः तु पुनः पुनः यज्जायते, पुनः पुनः या क्रिया अथवा यत्किमपि कार्यं जायते सः अतिशयार्थः भवति इति भेदः। नाम नैरन्तर्यार्थे अतिशयार्थे च एवं भेदः भवद्भिः स्वीकरणीयः इति भावः। तत् स्पष्टं नास्ति महोदय, एकवारं वदति वा? नाम नैरन्तर्य। नैरन्तर्यं नाम कण्टिन्यू। हा, सत्यम्। अतिशय नाम अधिकम् अथवा पुनः पुनः इति। पौनः पुण्यमिति लिखितं किल? हा, तदेव अतिशयस्तु पौनः पुण्यम्। पौनः पुण्यम्। पुनः पुनः पौनः पुण्यम् इत्युक्ते पुनः पुनः किल? पुनः पुनः इत्यस्य भावः पौनः पुण्यम्। आ, अस्तु। नैरन्तर्यम् इति को भेदः तत्र द्वयोः मध्ये? कयोः मध्ये? अतिशयः अपि च नैरन्तर्यम् इत्यनेन द्वयोः भेदः कः? तत्रापि पुनः पुनः एव चलति किल? अन्याक्रियायाः व्यवधानं नास्ति किल? न, पुनः पुनः इत्यत्र कदाचित् अन्या क्रिया मध्ये व्यवधानभूता भवितुमर्हति। यथा ओ, उदाहरणाय अस्तु। भवती पाकं कुर्वती अस्ति, तत्र मध्ये पठन्ती अपि अस्ति। किञ्चित् पठित्वा निमेषं यावत् एकां पङ्क्तिं पठित्वा अथवा दूरवाण्यां किमपि सन्देशम् अथवा दृष्ट्वा पुनः पाकम् आरभते। पुनः किमपि कार्यं करोति, अन्यत् कार्यं करोति, अन्या क्रिया काचित् भवति, पुनः पाकम् आरभते। एवं सङ्गतिः करणीया इति चिन्तयामि। महोदय अर्थद्वयम् अस्ति अत्र। कुत्र? अतिशय केवल केवल पौन पुण्यम इत्यर्थे नाम तद् अथवा। आधिक्यम् इत्यपि अवगन्तुं शक्यते। अस्तु। भृशार्थः यथा तत्र अस्ति खलु यङ् प्रत्ययविधायकं सूत्रं किम् अस्ति? धातोरेकाचो हलादेः क्रियासमभिहारे यङ्। तर्हि तत्र क्रियासमभिहारः इत्यस्य अर्थद्वयमुच्यते। किम्? भृशम् अथवा पौनः पुण्यम्। भृशं नाम अधिकम्, अत्यधिकं तदत्र आगमिष्यति अपि। अत्र पश्यन्तु अग्रे प्रथमायां हाँ। अतिवेलभृश। अतः अधिकं पौनः पुण्यम् इति भृशार्थः। एवं रीत्या एते अर्थाः स्वीकर्तुं शक्यन्ते। अस्तु महोदय। अगेन एंड अगेन पौनः पुण्यम्, निरन्तरं कण्टिन्यू इति चिन्तयामि। अग्रे भवन्तः अपि सूक्ष्मं चिन्तनं कुर्वन्तु, पश्यामि। सम्यक्। वंशी जी। आं महोदय, अवगतम्। अतिशयः अतिशेते, अति उपसर्गपूर्वकात् शीङ् धातोः शीङ् शयने इति धातुः भवति, परन्तु अति इत्यनेन अर्थः भिन्नः जायते। नन्दिग्रहीपचादिभिर्णिन्य च इत्यनेन च प्रत्ययः क्रियते। अतिशि अ गुणः अयादेशः अतिशयः इति भवति। यद्वा अतिशयनम् इत्यपि अर्थः भवितुम् अर्हति। तथा चेत् एरच् इत्यनेन भावे तत्र अच् प्रत्ययः भवति। पचाद्यच् इति अपि शक्यते। एरच् इत्यनेन भावार्थकः अच् प्रत्ययोऽपि शक्यते। अतिशयः इति प्रयोगः सिद्धः भवति।
अतिशेते अभिभवति अनेन अतिपूर्वकात् शीङः एरचिति न न एतत् खण्डनमस्ति त्यज्यते अग्रिमं पश्यामः महोदय अत्र वदतु वदतु कुत्र शब्दः नागच्छति रजनीश जी भवतः शेते इति पुनः वदतु शब्दः न श्रुतः हा, इदानीं श्रूयते महोदय? हा, किञ्चित् अल्पः एव श्रूयते परन्तु श्रूयते वदतु हा, महोदय अतिशेते इत्युक्ते अधिकं शेते, किन्तु अत्र हा, विवक्षिता अर्थो भिन्नं न महोदय, अतिशय अधिकं शयनं करोति इति अर्थः न अति उपसर्गपूर्वकात् अत्र तदेव नाम आधिक्यार्थः पौनःपुण्यार्थः गम्यते अस्ति इत्युक्ते उपसर्गात् आम् बलात् अर्थ भिन्ना आम् जाता। आम् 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 अस्तु तथा महोदय, अत्र अत्र कीदृशः समासः अस्ति अतिशेते इति? उपपदसमासः उपपत्समासः, अस्तु। अति अस्तु अग्रे किमस्ति भरः तत्र भृभर्त्सने इति क्रियादिः धातुः गृहीतः करणे करणे अर्थे न न न एतदपि खण्डनमस्ति ऋदोरपि इति तन्न जुटपादप्रसङ्गात् एषा अस्ति व्युत्पत्तिः पूर्वं व्युत्पत्तिः तु केनचन अन्येन उक्ता सा खण्डिता अनेन तत् त्यज्यताम् एतत् स्वीक्रियताम् भृभरणे इति धातोः पचाद्यच् इत्यनेन अच् भवति धातोः ऋकारस्य अर् इति गुणः भवति भरः इति सिद्ध्यति यद्वा अन्यमपि प्रकारं कथयति भरणं पुंससंज्ञायां घः प्रायेण घः प्रत्ययो वा ऋदोरपि इत्यनेन अप् प्रत्ययो वा एवं घः प्रत्ययेन अप् प्रत्ययेनापि भृधातोः भरशब्दः सिद्धः भवति कोऽर्थः स एव अर्थः सः कः अतिशयार्थः एव सम्यक् महोदय अत्रापि भरति इति कथं समन्वयम्? अतिशय इति अर्थे भरति इति। तदेव अ, पौनःपुण्यक्रियाभरणम् अत्र जायते अस्तु इति किमपि समन्वयनं करणीयम् अथवा धातूनाम् अर्थान्तरं भवति धातूनाम् अनेकार्थाः भवन्ति इत्यपि सिद्धान्तः अस्ति एव सर्वत्रापि धातोः प्रसिद्धः अर्थः एव सर्वत्र समन्वेति इति नापि भवति लक्ष्यानुसारं प्रयोगानुसारम् अर्थाः स्वीक्रियन्ते धातूनाम् अनेकार्थत्वम् इति वैयाकरणानां सिद्धान्तः अस्ति एव हम्म। उपसर्गान्तरनिवृत्त्यर्थं निर्भरः इत्युक्तम् तत्र निर्भरशब्दः अपि अस्ति निर्भरः निर्भरः इति न उक्तं खलु नपुंसकलिङ्गे उक्तं निर्भरम् इति निर्भरः इति कुत्र उक्तम् अतिशयो भरः उपसर्गान्तरनिवृत्त्यर्थं निर्भरः निवृत्त्यर्थम् इत्युक्ते तत्र को अर्थः अन्यस्य उपस् उपसर्गस्य निवृत्तिः भवतु इति ओ एवम् अतः निर्भरः इत्युक्तं परन्तु पाठे तु निर्भरम् इति दृश्यते खलु अत्र पश्यन्तु निर्भरं तर्हि निर्भरः इति कुत्र उक्तं न ज्ञायते एतदपि चिन्तनीयम् अग्रे गच्छामः अग्रिमः शब्दः अस्ति अतिवेलः अतिक्रान्तं वेला वेलां मर्यादा नाम अत्र मर्यादा न भवति नैरन्तर्यं कदा यावत् तद् नैरन्तर्यं वक्तुं न शक्यते मया नैरन्तर्येण किमपि कार्यं करणीयम् अस्ति तत् कदा यावत् इति न तत्र लिमिटेशन् यदस्ति तत् अतिक्रान्तं भवति वेला मर्यादा इति अर्थः स्वीकृतः वर्तते अत्यादयः क्रान्ताद्यः इत्यनेन वार्तिकेन तत्पुरुषः समासः भवति अति
वेला तदनन्तरं गोस्त्रीयोरुपसर्जनस्य तेन उपसर्जनः ह्रस्वः भवति अतिवेल विभक्तिकार्ये कृते अतिवेलम् इति शब्दः सिद्धः भवति अपि च अतिवेलवृषात्यर्थात् अर्थात् मात्रोद्गाढनिर्भरम् इति समाहारद्वन्द्वः अस्ति खलु एते शब्दाः नपुंसकलिङ्गे एव सन्ति अतिशयभर इति पुंलिङ्गे अतिवेलं भृशम् अत्यर्थम् अतिमात्रम् उद्गाढं निर्भरं तीव्रम् एकान्तं नितान्तम् इतः परं सर्वेपि शब्दाः ये श्लोके सन्ति ते नपुंसकलिङ्गे एव सन्ति अतः अतिवेलम् इति सिद्ध्यति भृशं भृशते भृशु भ्रंशु अधः पतने इति धातुः अस्ति अन्तर्भावितण्यर्थात् अत्र फुट्नोट् मध्ये किं कथयति भृश्यतीति युक्तम् अस्य दिवादिष्वेव उपलभ्यमानत्वात् नाम भृशधातु दिवादिषु एव अस्ति इति अस्तु तर्हि एषः अत्र सम्यक् न लिखितवान् व्याख्याता इति पुस्तकस्य सम्पादकः कथयन् अस्ति नाम भृशते इति प्रयोगः एव न भवति भृश्यति इति वक्तव्यम् इति अस्तु दिवादिषु एव एषः धातुः दृश्यते इति अन्यत् रिक्तकाले भवन्तः अपि धातुपाठं पश्यन्तु भवतु तर्हि भृश इति धातोः अन्तर्भागणर्थात् अत्र निजर्थः अस्ति परन्तु णिच् नास्ति युगपदज्ञा प्रीगिरः इत्यनेन कप् प्रत्ययः क्रियते भृश क इत्यस्य अ अवशिष्यते वस्तुतः णिच् तु अत्र तस्य अर्थः अस्ति परन्तु णिच् नास्ति इति एषः कथयन् अस्ति भर्षयति इति वा किमपि विग्रहः करणीयः स्यात् न न परन्तु सत्यं तथा विग्रहः न क्रियते अन्तर्भावजन्यर्थः अस्ति चेदपि णिच् न श्रूयते तावदेव णिजर्थः तत्र भवति इति तर्हि भृश क क अस्ति कित् अतः कारणात् पुगन्तलघुपदस्य चैतन्येन गुणः अपि न भवति विभक्तिकार्ये कृते भृशम् इति सिद्ध्यति सम्यक् महोदय भृशु भ्रंशु अधः पत्ने इति भ्रश धातु इति अर्थः। धातुद्वयमस्ति यत् भ्रंशु इति भिन्नः धातुः अस्ति तत्र धातुपाठे तत् धातुद्वयं युगपत् पठितं स्यात् द्वयोः अर्थः अधः पतनम् इति अस्ति तावदेव अस्तु अस्तु। अग्रे अस्ति अर्था अत्यर्थम् इति अस्ति खलु अर्थः निवृत्तिः विषयो वा तम् अतिक्रान्तम् अत्यर्थम् अर्थशब्दस्य अत्र निवृत्तिः इति कृतः वर्तते अर्थशब्दस्य अर्थः निवृत्तिः अथवा विषयः नाम निवृत्तिः न भवति अत्र नैरन्तर्यं कण्टिन्यू एव भवति इति न न न न न। निवृत्ति हा सत्यं निवृत्तिः न भवति निवृत्तेः अतिक्रमणं भवति अथवा कस्यचन विषयस्य अतिक्रमणं भवति अतः तदेव अत्यादयः क्रान्ताद्यर्थद्वितीय इत्यनेन समासे अतिक्रान्तम् इति सिद्धं भवति अत्यर्थम् इति अत्यर्थमपि तर्हि अतिशयस्य नामान्तरं भवति महोदय अत्र गतिसमासः अस्ति इति अर्थः। अ, न तत्पुरुषः अस्ति गतिसमासः नास्ति विग्रहेण ज्ञायते तत् तम् अतिक्रान्तम् तद् अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति तत्पुरुषसमासस्य वार्तिकं च भवति अत्यर्थम् अव्ययीभावसमासः भवति वा अत्यर्थम् न न न न। अव्ययी हा तथा विवक्षा कापि अस्ति चेत् भवितुमर्हति अव्ययीभावसमासः अपि यथा भवितुमर्हति अ, तत्र अस्ति खलु अत्ययार्थे अपि भवति खलु अतिहिमं हिमस्य अत्ययः अतिहिमम् अत्ययः अत्ययः अर्थस्य अत्ययः नाम नाशः तदत्यर्थं तथा चेत् अव्ययीभावः भवितुमर्हति परन्तु सा विवक्षा नास्ति खलु अत्र तत्र तु अर्थस्य निवृत्तिविषयः वा इति उक्तं किल कुत्र तत्र समासे हा अर्थो निवृत्तिविषयः वा तम् अतिक्रान्तम् अत्यर्थम् नाम अर्थः इस् इक्वल् टु निवृत्तिः अथवा विषयः
विषयः निवृत्तिः समानार्थको नास्ति किल। निवृत्तिः इत्युक्ते तत्र तस्य अपगमनमस्ति इति अर्थः अस्ति किल। आम् आम्। तर्हि अर्थः इत्युक्ते अर्थद्वयमस्ति वा निवृत्तिः। अर्थशब्दस्य अर्थद्वयमस्ति। ओ एवं वा, अस्तु अस्तु। निवृत्तिः अत्र हम्म, पश्यतु विसर्गः अस्ति, वि उपरि रेफः अस्ति अत्र पश्यतु। तत्र नादृश हा। नाम निवृत्तिविषयः इति नास्ति, निवृत्तिर्विषयो वा, अत ओ एव वा इत्युक्तवान्। निवृत्तिर्विषयो वा, अस्तु। तर्हि यदि निवृत्तिः अस्ति अत्यर्थम् इति वक्तुं समासं अवीभवसमासः अपि भवितुम् अर्हति न भो। हा, परन्तु सा विवक्षा नास्ति। विवक्षा अव्ययीभावसमासे तत्र अतिशब्दस्य प्रयोगः अत्ययार्थे दृश्यते। हा हिमस्य, हिमस्य अत्यर्थे अत्ययः अतिहिमं, नाम सत्यम्। हिमस्य नाशः इति। सा तत् विवक्षा। निवृत्तिः एव अस्ति न, यदि अर्थः निवृत्त्यर्थे अस्ति। हिमस्य हा, नाशः, हिमस्य निवृत्तिः। निवृत्तिः भिन्ना, नाशः भिन्नः खलु। ओ एवम्, अस्तु। आम्। हम्म, अस्तु। अहं सन्ध्यावन्दनात् निवृत्तः, अतः हम्म, सन्ध्यावन्दनात् निवृत्तिः जाता इति वदामः चेत् सन्ध्यावन्दनस्य नाशः जातः इति न। एवम्, अस्तु अस्तु। क्वचित् भवितुमपि अर्हति, यथा इदानीम् आत्मनः शरीरात् निवृत्तिः जाता, तत्र नाशार्थः अपि भवितुम् अर्हति। मम आत्मा गतः, शरीरं तु अत्र स्थितम् इति भावः। परन्तु अत्र नाशार्थः न विवक्षितः अस्ति इति भावः। एवमस्ति। अग्रे अतिमात्रम् इति अस्ति। मात्रा स्तोकम्, स्तोकं नाम अल्पम्। ताम् नाम मात्राम् अतिक्रान्तम्, अतिमात्रम् अत्रापि अत्यादयः क्रान्ताद्यर्थ इत्यनेन समासः भवति। मात्राशब्दस्य कः अर्थः उक्तः? स्तोकः। स्तोकः नाम तत्र अल्पं, न्यूनम् इति भवति। गोश्रीरुजरन् इति ह्रस्वः, मात्रा इत्यत्र आ इत्यस्य ह्रस्वः भवति, तावदेव। उद्गाढम्, उद्गाहते स्म, उदुपसर्गपूर्वक गाहु विलोढने इत्यनेन क्तप्रत्ययः भवति। उद्गाहता, हम्म? झषस्तथोर्धो होढ इत्यनेन हकारस्य ढकारः, उद्गाढ त। झषस्तथोर्धोधः इत्यनेन तकारस्य धकारः, उद्गाढ ध। ष्टुत्वम्, उद्गाढ ढ, ढोढे लोपः, उद्गाढ। सु अम् पूर्वरूपम् उद्गाढम् इति। एतदपि अतिशयार्थस्य एकं नाम वर्तते। सम्यक्। निर्भरम्, महोदय अत्र उद्गाहते इति को अर्थः इदानीं कथं। गाहु धातुः तु विलोडनार्थे अस्ति, उदुपसर्गपूर्वकात् तदेव स एव अर्थः तर्हि स्वीकरणीयः। किं नैरन्तर्यार्थः इत्येव भाति, विशेषस्तु द्रष्टव्यम्। अस्तु। निर्भरः, निःशेषेण भरः अत्र। निरुपसर्गपूर्वकात् भृधातोः तत्र यथा पूर्वम् अस्माभिः अच् वा अप् वा घ वा कृतः तद्वदेव निर्भरम् इति शब्दः अपि साधयितुं शक्यः इति अस्ति। तीव्रादीन् शब्दान् अग्रिमपाठे पठिष्यामः मान्यः। कश्चन प्रश्नः अद्यतनपाठमादाय अस्ति चेत् वदन्तु। महोदय निशेषेण इति को अर्थः अत्र निर् इति उपसर्गः अस्ति महोदय। हा, निःशेषेण, निःशेषार्थे निर इति अस्ति, नाम सम्पूर्णार्थे अस्तु। इति। महोदय तत्र अतिमात्रम् इत्यस्यापि तत्र अव्ययीभावसमासः मात्रा स्तोकं तत्रापि न भवति वा हा, तत्र। अत्र अत्र नास्ति। तथा चेत् मात्रायाः अत्ययः नाम नाशः। मात्रा स्तोकम् इति लिखितं किल तत्
अत्र स्तोकार्थे अपि भवति वा न विस्मरामि हाँ, अहं न यदि वस्तुतः नाशविवक्षा क्रियमाणा अस्ति तर्हि अव्ययीभावः अपि स्वीक्रियताम्, चिन्ता नास्ति। नाम अत्र नैरन्तर्यम् अस्ति, नैरन्तर्यं न, अतिशयार्थः अत्र वर्तते। अतः अत्र स्तोकस्य नाशः अस्ति, परन्तु अस्तु। युक्तिः नास्ति वस्तुतः तत्र तावत् उत्तमं न भासते, सः अर्थः तावान् उत्तमः न भासते, सङ्गतः न भासते। तर्हि उपपदसमासः भवति वा एवम् तत्? एवम्। एवम् अस्तु अस्तु। न न, तत्पुरुषः, उपपदः अपि तत्पुरुषभेदः, तत्पुरुषसमासः अस्ति अत्र। एवम्। अ, तदेव तत्र प्रादिसमासस्येव भेदाः एते सन्ति, तत्र द्वित्राणि वार्तिकानि पठितानि सन्ति। प्रादयः गताद्यर्थे प्रथमया, अत्यादयः क्रान्ताद्यर्थे द्वितीयया, एवं आम् रीत्या आम् तत्पुरुषभेदः एव एषः अस्ति, एवमस्ति मन्ये। सम्यक्, तर्हि आं अग्रिमे महोदय। पाठे अग्रिमं विषयमादाय पुनः पठिष्यामः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सश्रिये चामृताय च। एवञ्च अस्माकं क्रमे एषः पञ्चषष्टितमः पाठः, षट्षष्टितमः च श्लोकः अद्य सम्पन्नः। अग्रिमपाठे अग्रिमविषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमस्कारेभ्यः भवद्भ्यः।